ॐ गणनान् त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिविश्सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजयभिर्वाजनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अदषष्ठः सर्गः। सनिकामं विमानेषु विषण्णः कामरूपधृत् विचचार पुनर्लङ्कां लाघवेन समन्वितः। सनिकामं विमानेषु विषण्णः कामरूपधृत् विचचार पुनर्लङ्कां लाघवेन समन्वितः। आससादात लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतम् रक्षितं राक्षसैर्घोरैः सिंहैरिव मदन्वनं सिंहैरिव महद्वनं समीक्षमाणो भवनं चकासे कपिकुञ्जरः रोप्यकोपहितैश्चित्रैस्तोरणैर्हेमभूषितैः विचित्राभिश्च कक्ष्याभिर्द्वारैश्च रुचिरैर्वृतम् गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितमसंहार्यैर्हयैस्यन्दनयायिभिः सिंहव्याघ्रातनुत्राणैर्दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं पराध्यासनभाजनं महारथसमावासं महारथमहास्वनं दृश्यैश्च परमोदारैस्तैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनं वराभरणसंह्रादैः समुद्रस्वननिस्वनं तद्राजगुणसम्पन्नं मुख्यैश्चागरुचन्दनैः महाजनैः समाकीर्णं सिंहैरिव महध्वनं भेरीमृदङ्गाभिरुतं शङ्खघोषनिनादितं नित्यार्चितं पर्वहुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीरं समुद्रमिव निस्वनं महात्मनो महाद्वेष्म महारत्नपरिच्छदम् महारत्नसमाकीर्णं ददर्श स महाकपिः विराजमानं वपुषा गजास्वरदसङ्कुलं लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमान् तत्र रावणस्य समीपतः गृहाद् गृहं राक्षसानामुद्यानानि च वानरः वीक्षमाणो ह्यसंतस्तप्रासादां चचारसः अवप्लुत्य महावेगप्रहस्तस्य निवेशनं
ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् अदमेघप्रतीकासं कुम्भकर्णनिवेशनं विभीषणस्य च तदा पुप्लुवे स महाकपिः महोदरस्व च गृहं विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनं विद्युन्मालेस्तदैव च वज्रदंशस्य च तदा पुप्लुवे स महाकपिः शुकस्य च महातेजाः सारणस्य च धीमतः तदा चेन्द्रजितो वेश्म जगाम हरियूथपः जम्बुमालेः सुमालेश्च जगाम हरिसत्तमः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तदैव च वज्रकायस्य तदा पुप्लुवे स महाकपिः धूम्राक्षस्य स सम्पातेर्भवनं मारुतात्मजः विद्युद्रूपस्य भीमस्य गणस्य विगणस्य च सुकनासस्य वक्रस्य शटस्य विकटस्य च ह्रस्वकर्णस्य दंशस्य रोमशस्य च रक्षसः यद्दोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वयेन्द्रजिह्वानां तदा हस्तिमुखस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि क्रममाणक्रमेणैव हनुमान् मारुतात्मजः तेषु तेषु महार्हेषु भवनेषु महायशः तेषामृद्धिमता मृद्धिं ददर्श स महाकपिः सर्वेषां समतिक्रम्य भवनानि समन्ततः आससादातलक्ष्मीवान् राक्षसेन्द्रनिवेशनं रावणस्योपशायिन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसैर्विकृते क्षणाः शूलमुद्गरहस्ताश्च शक्तितोमरधारिणीः ददर्श विविधान् गुल्मान् तस्य रक्षपतेर्गृहे राक्षसांश महाकायान् नानाप्रहरणोद्यतान् रक्तान् श्वेतान् सितांश्चापि हरीं चापि महाजवान् कुलीनान् रूपसम्पन्नान् गजान् परुगजारुणान् गजान् परगजारुणान् निष्ठितान् गजिशिक्षायामैरावतसमान् युधिं निहन्त्रोन् परसैन्यानां गृहे तस्मिन् ददर्श सः क्षरतश्च यदा मेघान् स्रवतश्च यदा गिरीन् मेघस्तनितनिर्घोषान् दुर्दर्शान् समरे परैः सहस्रं वाहिनीस्तत्र जाम्बूनदपरिष्कृताः हेमजालपरिच्छन्नास्तरुणादित्यसन्निभाः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः सकपिर्मारुतात्मजः लतागृहाणि चित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानपि कामस्य गृहकं रम्यं दिवा गृहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने समन्दरगिरिप्रख्यं मयूरस्थानसङ्कुलं ध्वजयष्टिभिराकीर्णं ददर्श भवनोत्तमम् अनेकरत्नसङ्कीर्णं निधिजालसमावृतं धीरनिष्ठितकर्मान्तं गृहं भूतपतेरिव अर्चिर्भिश्चापि रत्नानां तेजसा रावणस्य च विरराजादतद्वे स्मरस्मिवानिवरश्मिभिः जाम्बूनदमयान्येव शयनान्यासनानि च भाजनानि च मुख्यानि ददर्श हरियूदपः मध्वासवकृतक्लेदं मणिभाजनसङ्कुलं मनोरममसम्भादं कुबेरभवनं यथा
नूपुराणाञ्च घोषेण काञ्चीनां निनदेन च मृदङ्गतलघोषैश्च घोषवद्भिर्विनादितं प्रासादसङ्घातयुतं स्त्रीरत्नशतसङ्कुलं सुव्योढकक्ष्यं हनुमान् प्रविवेश महागृहम् मृदङ्गतलघोषश्च घोषवद्भिर्विनादितं प्रासादसङ्घातयुतं स्त्रीरत्नशतसङ्कुलं सुव्योढकक्ष्यं हनुमान् प्रविवेश महागृहम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे षष्ठः सर्गः समाप्तम्। आपदपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अध सप्तमः सर्गः। सवेश्मजालं बलवान् ददर्श व्यासक्तवैडूर्यसुवर्णजालं यदा महत्प्रावृष्टिमेघजालं विद्युत्पिनद्धं सविहङ्गजालं समेष्वजालं बलवान् ददर्श व्यासक्तवैडूर्यसुवर्णजालं यदा महत्प्रावृषिमेघजालं विद्युत्पिनद्धं सविहङ्गजालं निवेशनानां विविधाश्च शाला प्रधानशङ्कायुधचापशालाः मनोहराश्चापि पुनर्विशाला ददर्श वेश्मादिषु चन्द्रशालाः गृहाणि नानावसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श स्वबलार्जितानि तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि ततो ददर्शोत्थितमेघरूपं मनोहरं काञ्चनचारुरूपं रक्षोधिपस्यात्मबलानुरूपं गृहोत्तमं ह्रप्यतिरूपरूपं रक्षोधिपस्यात्मबलानुरूपं गृहोत्तमं ह्यप्रतिरूपरूपम् महीतले स्वर्गमिव प्रकीर्णं श्रियाज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारीप्रवेकैरिव दीप्यमानं तटिद्भिरम्बोदवदर्श्यमानम् हंसप्रवेकैरिव बाह्यमानं श्रियायुतं के सुकृतां विमानम् यदा नगाग्रं बहुधातु चित्रं यदा नभश्चग्रहचन्द्रचित्रं ददर्श युक्तीकृतमेघचित्रं विमानरत्नं बहुरत्नचित्रं महीकृता पर्वतराजिपूर्णा शैलाकृता वृक्षवितानपूर्णाः वृक्षाकृता पुष्पवितानपूर्णा पुष्पं कृतं केसरपत्रपूर्णम् कृतानि वेश्मानि च पाण्डुराणि तदा सुपुष्पाण्यपि पुष्कराणि कृतानि वेश्मानि च पाण्डुराणि तदा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि धन्यानि चित्राणि तदा वनानि पुष्पाह्वयं नानुविराजमानं रत्नप्रभाभिश्च विवर्धमानं वेश्मोत्तमानामपि चोच्यमानं महाकपिस्तत्र महाविमानं कृताश्च वैडूर्यमया विहङ्गा रूप्यप्रबालैश्च तदा विहङ्गाः चित्राश्च नानावसुभिर्भुजङ्गा जात्यानुरूपास्तुरगा सुभङ्गाः प्रवालजाम्बूनदपुष्पपक्षा सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भान्ति पक्षा कृता विहङ्गा सुमुखा सुपक्षाः नियुज्यमानास्तु गजासु हस्ता सकेशराश्चोत्पलपत्रहस्ताः बभूव देवी च कृतासु हस्ता लक्ष्मीस्तदा पद्मिनी पद्महस्ता
इतीव तद्गृहमभिगम्य शोभनं समिस्मयो नगमिरचारुचोभनम् पुनश्च तत्परमसुगन्धिसुन्दरं हिमात्यये नगमिव चारुकन्दरं ततः सतां कपिरभिपत्यपूजितां चरन्पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुतां सुपूजितां सुदुःखितपतिगुणवेगनिर्जितां ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवदति दुःखितं मनः प्रविचरतो महात्मनः ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवदति दुःखितं मनः सुचक्षुषु प्रविचरतो महात्मनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे सप्तमः सर्गः। आपदामभर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्तमास्थाय दुःखक्षयकरो भव। अध अष्टमः सर्गः। सतस्य मध्ये भवनस्य संस्थितं महद्विमानं बहुरत्नचित्रितं प्रतप्तजाम्बूनदजालकृत्रिमं ददर्श वीरपवनात्मजः कविः। सतस्य मध्ये भवनस्य संस्थितं महद्विमानं बहुरत्नचित्रितं प्रतप्तजाम्बूनदजालकृत्रिमं ददर्श वीरपवनात्मजः कविः। तदप्रमेया प्रतिकारकृत्रिमं कृतं स्वयं स्वादिति विश्वकर्मणा दिवङ्गतं वायुपते प्रतिष्ठितं यराजतादित्यपदस्य लक्ष्मवत् न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महार्हरत्नवत् न ते विशेषा नियता सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत् तपःसमाधानपराक्रमार्जितं मनःसमाधानविचारचारिणम् अनेकसंस्थानविशेषनिर्मितं ततस्ततस्तुल्यविशेषदर्शनं मनःसमाधाय तु शीघ्रगामिनं दुरावरं मारुततुल्यगामिनं महात्मनां पुण्यकृतां महद्दिनां यशस्विनामग्रमुदामिवालयम् विशेषमालम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यं कुण्डलशोभितानना महाशना व्योमचराणि चाचरः विवृत्तविध्वस्तविशाललोचना महाजवा भूतगणा सहस्रशः वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि कान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं ददर्श तत्त्वानरवीरसत्तमः वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि कान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं ददर्श तद्वानरवीरसत्तमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे अष्टमः सर्गः समाप्तम्। आपदमपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्तमास्ताय दुःखक्षयकरो भव। अध नवमः सर्गः। तस्यालयवरिष्ठस्य मध्ये विपुलमायतं ददर्श भवनश्रेष्ठम् अनुमान् मारुतात्मजः। तस्यालयवरिष्ठस्य मध्ये विपुलमायतं
ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः अर्धयोजनविस्तीर्णमायतं योजनं हि तत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलं मार्गमानस्तु वैदेहीं सीतामायतलोचनां सर्वतः परिचक्राम हनुमानरिषूदनः उत्तमं राक्षसावासं हनुमानवलोकयन् आससादातलक्ष्मीवान् राक्षसेन्द्रनिवेशनम् चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तदैव च परिक्षिप्तमसंवादं रक्ष्यमाणमुदायुधैः राक्षसीभिश्च पत्नीभिरावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतं तन्नक्रमकराकीर्णं तिमिङ्गिलजुषाकुलं वायुवेगसमादूतं पन्नगैरिव सागरं या हि वै श्रवणे लक्ष्मीर्याचेन्द्रे हरिवाहने सा रावणगृहे सर्वा नित्यमेवानपायिनी या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वां बुद्धिरक्षो गृहेष्विह तस्य हर्म्यस्य मध्यस्थं वेश्मचान्यः सुमिर्मितं बहुनिर्यूहसङ्कीर्णं ददर्श पवनात्मजः ब्रह्मणोऽर्धे कृतं दिव्यं दिवि यद्विश्वकर्मणा विमानं पुष्पकन्नाम सर्वरत्नविभूषितं परेण तपसा लेवे यत्कुबेरपितामहत् कुबेरमोजसा जित्वा लभे तद्राक्षसेश्वरः ईहा मृगसमायुक्तैः कार्तस्वरहिवर्ण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया मेरुमन्दरसङ्कासैरुल्लिकद्दिरिवाम्बरं कूटागारैः शुभाकारैः सर्वतः समलङ्कृतं ज्वलनार्कप्रतीकासं सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तं चारुप्रवरवेदिकं जालवातायुनैर्युक्तं काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकं विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितं चन्दनेन च रक्तेन तपनीयनिवेन च सुपुण्यगन्धिना युक्तमादित्यतरुणोपमं कूटागारैर्वाराकारैर्विविधैः समलङ्कृतं विमानं पुष्पकं दिव्यमारुरोहमहाकपिः ततस्तः स तदा गन्धं पानवक्ष्यान्नसम्भवं दिव्यं सम्मोर्च्छितं जग्रद्रूपवन्तमिवानिलं सगन्धस्तं महासत्तं बन्धुर्बन्धुमिवोत्तमम् इह येह्युत्युवाचेव तत्र यत्र स रावणः ततस्तां प्रस्थितस्यालां ददर्श महतीं शुभां रावणस्य मनःकान्तां कान्तामिव वरस्त्रियं मणिसोपानविकृतां हेमजालविराजितां स्फाटिकैरावृततलां दन्ताश्चरितरूपिकां मुक्ताभिश्च प्रबालैश्च रूप्यचामीकरैरपि विभूषितां मणिस्तम्भैः सुबहंस्तबभूषितां समैरुजुभिरच्युच्चैः समन्तास्सु विभूषितैः स्तम्भैः पक्षैरिवात्युच्चैर्दिवं सम्प्रस्थितामिव महत्या कुतयास्तीर्णां पृथिवी लक्षणाङ्कयां पृथिवीमिव विस्तीर्णां सराष्ट्रगुहमालिनीं नादितां मत्तविहगैर्दिव्यगन्धादिवासितां पर्यार्धास्तरणोपेतां रक्षोदीपनिषेवितां
धूम्रामगरुधूपेन विमलां हंसपाण्डुरां चित्रां पुष्पोपहारेण कल्माषीमिव सुप्रभां मनः संह्लादजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यां श्रियःसञ्जननीमिव इन्द्रियाणीन्द्रियार्थैश्च पञ्चभिरुत्तमैः तर्पयामास मातेव तदा रावणपालितां स्वर्गोऽयं देवलोकोऽयमिन्द्रस्येयं पुरी भवेत् सिद्धिर्वेयं परा हि स्यादित्या मन्यत मारुतिः प्रध्यायत इवापश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च अच्चिर्विभूषणानां च प्रदीप्तेत्यभ्यमन्यत ततो पश्यत्कुदासीनं नानावर्णाम्बरस्रजं सहस्रं वरनारीणां नानावेशविभूषितं परिवृत्तेर्धरात्रे तु पाननिद्रावसङ्गतं क्रीडित्वोपरतं रात्रौ शुष्वापबलवत्तदा तत्प्रसुप्तं विरुरुचे निःशब्दान्तरभूषणं निःशब्दहंसभ्रमरं यदा पद्मवनं महत् तासां संवृतदन्तानि मीलिताक्षाणि मारुतिः अपश्यत्पद्मगन्धीनि वदनानि सुयोषिताम् प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बुभुस्तदा इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव पुल्लानि प्रार्थयन्ति पुनः पुनः इति चामन्यतः श्रीमानुपपत्या महाकपिः मेने हि गुणतस्तानि समानि शैलोद्भवैः सा तस्य सुशुभे शाला ताभिस्त्रीभिर्विराजितां शारदीवप्रसन्नाद्यौ ताराभिरभिशोभितां स च ताभिः परिवृतः सुशुभे राक्षसाधिपः यदा ह्युडपतिः श्रीमांस्ताराभिरभिसंवृतः याश्च वन्तेऽम्बरात्ताराः पुण्यशेषसमावृताः इमास्ताः सङ्गता कृष्णा इति मेने हरिस्तदा तारानामिव सव्यक्तं महतीनां शुभार्चिषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषितां व्यावृत्तगुरुपीनस्रक्प्रकीर्णवरभूषणाः पाणव्यायामकालेषु निद्रापहृतचेतसः यावृत्ततिलिका काचित्काश्चिदुद्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च काचित्परमयोषितः मुक्ताहारावृताश्चान्याः काचिद्विस्रस्तवाससः या विद्धरचनादामाः किशोर्य इव वाहिताः सुकुण्डलधराश्चान्या विच्छिन्नमुदितस्रजः गजेन्द्रमुदिता पुल्ला लता इव महावनीं चन्द्रांशुकिरणाभाश्च हाराकाशिञ्च दुत्कटाः हंसा इव बभुःसुप्ताः स्तनमध्येषु योषिताम् अपरासां च वैडूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका युवा भवन् हंसकारण्डवाकीर्णाः चक्रवाकोपशोभिताः
आपगायवतारेजुर्जघनैः पुलिनैरिव किङ्किणीजालसङ्कोशास्ताहैम विपुलाम्बुजाः भावग्राहाय स्थिराः सुप्ता नद्य इवा बभुः मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ताश्च कासां चिन्मुखमारुतकम्पिताः उपर्युपरि वक्त्राणां यादूयन्ते पुनः पुनः तापताका इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णस्वर्णानां वक्त्रमूलेषु रेजिरे ववल्गुश्चात्रकासां चित्कुण्डलानि शुभार्चिषां मुखमारुतसंसर्गान् मन्दं मन्दं सुयोषितां चर्करासवगन्धैश्च प्रकृत्या सुरविस्सुकः तासां वदननिःश्वासः शिशेवे रावणं तदा रावणाननशङ्काश्च काञ्चिद्रावणयोषितः मुखानि स्मसपत्नीनामुपाजग्रन् पुनः पुनः अत्यब्दं सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरंस्तदा बाहूनुपनिधायान्या पारिहार्यविभूषितान् अंशुकानि च रम्यानि प्रमदास्तत्र शिशिरे अन्या वक्षसि चान्यस्यास्तस्या काचित् पुनर्भुजम् अपरात्वङ्कमन्यस्यास्तस्याश्चाप्यपरा भुजौ ऊरुपार्श्वकटे पृष्ठमन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमाणाः सुमध्यमाः एकीकृतभुजाः सर्वाः शुशुभस्तत्र योषितः अन्योन्यभुजसूत्रेण स्त्रीमाला घृदिता हि सा मालेव घृदिता सूत्रे शुशुभे मत्तषट्पदा लतानां माधवे मासि पुल्लानां वायुसेवनात् अन्योन्यमाला घृदितं संसक्तु कुशमोच्चयम् व्यतिवेष्टितसुस्कन्दमन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनं रावणस्य तत् उषितेष्वपि सुव्यक्तं न तासां योषितां तदा विवेकस्यक्य आधातुं भूषणाङ्गाम्बरस्रजां रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रैक्षन्ता निमिषा इव राजर्षिपितृदैत्यानां गन्धर्वाणां च योषितः राक्षसानां च या कस्या कन्या तस्य कामवशङ्गताः युद्धकामेन ताः सर्वा रावणेन हितां रावणेन हृता स्त्रियः समदा मदनेनैव मोहिताः काश्चिदागताः न तत्र काश्चित् प्रमदा प्रहस्य वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा विना वरार्हां जनकात्मजान्तां न चाकुलीना न च हीनरूपा न दक्षिणानानुपचारयुक्तां भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी इमा यदा राक्षसराजभार्या सुजातमस्येति हि साधुबुद्धेः पुनश्च सोचिन्तयदाट्टरूपो ध्रुवं विशिष्टा गुणतो हि सीता अदायमस्यां कृतवान् महात्मा लङ्केश्वरः
कष्टमनार्यकर्म पुनश्च शोचिन्त यदात्तरूपो ध्रुवं विशिष्टा गुणतो हि सीता अदायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 9मः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कालनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अध 10मः सर्गः। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनं। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनं। दान्तकाञ्चन चित्राङ्गैर्वैडूर्यैश्च वरासनैः महार्णास्तरणोपेतैरुपपन्नं महाधनैः। तस्य चैकतमे देशे सोऽग्र्यमाला विभूषितं ददर्श पाण्डुरं चित्रं ताराधिपतिसन्निभम्। जातरूपपरिक्षिप्तं चित्रभानुसमप्रभम् अशोकमाला विततं ददर्श परमासनं। वालव्यजनहस्ताभिर्विज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितं परमास्तरणास्तेर्नमाविकाजिनसंवृतं दामभिर्वरमाल्यानां समन्तादुपशोभितं तस्मिन् जीमूतसङ्काशं प्रदीप्तोत्तमकुण्डलं लोहिताक्षं महाबाहुं महारजतवाससं लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदंसतटिद्घनं वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणं सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरं क्रीडित्वोपरतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुकोवहम्। पीत्वाप्युतरतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपं निःश्वसन्तं यदा नागं रावणं वानरर्षभः आसाद्य परमोद्विग्नः सोपासत्पः सुभीतवत् अदारोहणमासाद्य वेदिकान्तरमाश्रितः सुप्तं राक्षसशार्दूलं प्रेक्षते स्म महाकपिः सुशुभे राक्षसेन्द्रस्यां स्वपतस्य यनोत्तमं गन्धहस्तिनि संविष्टे यदा प्रस्रवणं महत् काञ्चनाङ्गदनन्दौ च ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावतविशानाग्रैरापीडनकृतव्रणौ वज्रोल्लिखितपीनांसौ विष्णुचक्रपरीक्षितौ पीनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणनखाङ्गुष्टौ स्वङ्गुलीयकलक्षितौ संहतौ परिगाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरगौ शशक्षतजकल्पेन सुशीतेन सुगन्धिना चन्दनेन पराध्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्वदेवदानवराविनौ ददर्श स कपिस्तस्य बाहुशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव
ताभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः सुषुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः चूतपुन्नागसुरभिर्वकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धपुरप्सरः तस्य राक्षससिंहस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् मुक्तामणिविचित्रेण काञ्चनेन विराजितं मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननं रक्तचन्दनदिग्धेन तदाहारेण शोभिना पीनायतविशालेन वक्षसाभिविराजितं पाण्डरेणापविद्धेन क्षौमेण क्षतक्षेक्षणं क्षौमेन क्षतते क्षणम् महर्षेण सुसंवीतं पीतोनोत्तमवाससा महार्हेण सुसंवीतं पीतेनोत्तमवाससा माशराशिप्रतीकाशं निःश्वसन्तं भुजङ्गवतु गाङ्गे महति तोयान्ते प्रसुप्तमिव कुञ्जरम् चतुर्भिः काञ्चनैर्दीपैर्दीप्यमानचतुर्दिशं प्रकाशीकृतसर्वाङ्गं मेघं विद्युद्गणैरिव पादमूलगताश्चापि ददर्श सुमहात्मनः पत्नीः सप्रियभार्यस्य तस्य रक्षपतेर्गृहे शिशिप्रकाशवदनाश्चारुकुण्डलभूषिताः अम्लानमाल्याभरणा ददर्श हरियूदपः नुत्तवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः वराभरणदारिण्यो निषन्ना ददृशे हरिः वज्रवैडूर्यगर्भाणि श्रवणान्तेषु योषिताम् ददर्शतापनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरराजविमानं तन्नभस्तारागणैरिव मदव्यायामकिन्नास्ता राक्षसेन्द्रस्य योषितः तेषु तेष्ववकाशेषु प्रसुप्तास्ततनुपद्यमाम् तेषु तेष्ववकाशेषु प्रसुप्तास्ततनुमध्यमाः अङ्गहारैस्तदैवान्या कोमलैर्नृत्तशालिनी विन्यस्तशुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनी पोतमाश्रिता अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला पटहञ्चारु सर्वाङ्गी पीड्यसेते शुभस्तनी शिरस्य रमणं लब्ध्वा परिष्वज्येव भामिनी काञ्चिद्वंशं परिष्वज्य सुप्ता कमललोचना रहप्रियतमं गृह्य स कामेव च कामिनी विपञ्चीं परिगृह्यान्या नियता नृत्तशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी अन्या कनकसङ्काशैर्मृदुपीनैर्मनोरमैः मृदङ्गं परिपीड्याङ्गैः प्रसुप्ता मत्तलोचना भुजपार्श्वान्तरस्तेन कक्षगेन कुशोदरी पनवेन मसहानिन्द्या सुप्ता मदकृतश्रमां डिम्बमं परिगृह्यान्या तदैवासक्तडिण्डिमाम् डिण्डिमन् परिगृह्यान्या तदैवासक्तडिण्डिमां प्रसुप्ता तरुणं वत्समुपगृह्येव भामिनी काशिडाडम्बरन्नारी भुजसंयोगपीडितं कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता
कलसीमपविद्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पसबला मालेव परिमार्जिता पाणिभ्यां च कुशौ काचित् सुवर्णकलशोपमौ उपगुह्या बला सुप्ता निद्राबलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशा नना अन्या मालिङ्गशुश्रोणीं प्रसुप्ता मदविह्वला आतोऽध्यानि विचित्राणि परिष्वज्या परास्त्रियः निपीड्य च कुशैः सुप्ताः कामिन्यः कामुकानिव तासामेकान्तविन्यस्ते शयनां शयने शुभे ददर्श रूपसम्पन्नामपरां स कपिस्त्रियं मुक्तामणिसमायुक्तैर्भूषणैः सुविभूषितां विभूषयन्तीमिव तस्वस्त्रिया भवनोत्तमं गौरीं कनकवर्णाङ्गीमिष्टामन्तःपुरेश्वरीं कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीं सतां दृष्ट्वा महाबाहुर्भूषितां मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननन्दहरियूदपः आस्फोटयामास सुषुम्बपुच्छं ननन्दचिक्रीडजगौ जगाम स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम् आस्फोटयामास सुषुम्बपुच्छं ननन्दचिक्रीडजगौ जगाम स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे दशमः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्ताय दुःखक्षयकरो भवाम्।